जय श्री बालकृष्ण। श्रीमद् भागवत महापुराण दशम स्कंध के द्वितीय अध्याय का संस्कृत पाठ कर रहा हूँ। बाल मुकुंद जी कृपा कीजिए। प्रलंबका चारूरिणावर्त महाशनैः मुष्टिकारिष्ट दिवि पूतनाकेशिधेनुकैः। शिशुकोवाच। प्रलंबका चारूरिणावर्त महाशनैः मुष्टिकारिष्ट दिविध पूतनाकेशिधेनुकैः। अन्यैश्चासुरभूपालैर्बाणभौमादिभिर्युतः यदूनां कदनं चक्रे बलिमागधसंशयः। ते पीडिता निविशो कुरु पञ्चालकेकयान् शाल्वान् विदर्भान् निखदान् विदेहान् कोसलानपि। एके तमनुरुन्धाना ज्ञातयः पर्युपासते हथेषु खट्सु बालेषु देवक्या औग्रसेनिना। सप्तमो वैष्णवं धाम यमनन्तं प्रचक्षते गर्भो बभूव देवक्या हर्षशोकविवर्धनः। भगवानपि विश्वात्मा विदित्वा कंसजं भयं यदूनां निजनाथानां योगमायां समादिशत्। गच्छ देवी व्रजं भद्रे गोपगोभिर्लङ्कृतं रोहिणी वसुदेवस्य भार्यास्ते नन्दगोकुले। अन्याश्च कंसविघ्ना विविरेषु वसन्तिः देवक्या जठरे गर्भ शेखाख्यं धाम मामकं तत्सन्निकृष्य रोहिण्या उदरे सन्निविशेषय। अथाह मंसभागेन देवक्या पुत्रतां शुभे प्रापस्यामि त्वां यशोदायां नन्दपत्न्यां भविष्यसि। अर्चिष्यन्ते मनुष्यास्त्वां सर्वकामेश्वरेश्वरीं धूपोहार बलिभिः सर्वकामवरप्रदां। नामधेयानि कुर्वन्ति अस्थानानि च नरा भुवि दुर्गेति भद्रकालीति विजया वैष्णवीति च। कुमुदा चण्डिका कृष्णा माधवी कन्यकेति च माया नारायणी सानीं शारदेत्यम्बिकेति च। गर्भसङ्कर्षणात्तं वै प्राहुः सङ्कर्षणं भुवि रामेति लोकरमणात् बलं बलवदीक्षयात्। सन्निर्दिष्टे भगवता तथेत्योमिति तद्वचः प्रतिगृह्य परिक्रम्य गां गता तत्तथा करोत्। गर्भे प्रणीते देवक्या रोहिणीं योगनिद्रया अहो विसंसितो गर्भ इति पौराभिचुक्तषु। भगवानपि विश्वात्मा भक्तानां भयङ्करः आविवेशांस भागेन मन आनकदुन्दुभे। शवबिभ्यति पौरुषं धाम भ्राजमानो यथारिभिः रविः दुराशदो अतिदुर्धर्षो भूतानां सम्बभूवः। ततो जगन्मङ्गलमच्युताशं समाहितं शूरसूतेन देवी दधार सर्वात्मकपात्मभूतं काष्ठद्यथानन्दकरं मनस्तः। सा देवकी सर्वजगन्निवासिनं वासभूता नितरं नरेजे भोजेन्द्रगेहेऽग्निशिखेरुद्धा सरस्वती ज्ञानखले यथा सती। तां वीक्ष्य कंसः प्रभयाचि
जितान्तरं विरोचयन्तीं भवनं शुचिस्मितम् अहैकुमी प्राणहरे हरिर्गुहां ध्रुवं सितो जन्न परे मीदृशि किमद्य तस्मिन् करणीयमाशु मे जदर्थतन्तो न विहन्ति विक्रमं स्त्रियः श्वशुर्गुर्मत्यावबुधोऽयं यशः श्रियं हन्त्यनुकालमायुः स एक जीवन खलु संपरेतो वर्तेत ज्योत्यन्तनिशंसितेन देहे मृते तं मनुजा सपन्ति गन्ता तमोधं तनुमानिनो ध्रुवम् इति घोरतमाद्भावात् सन्निवृत्तः स्वयं प्रभुः आसते प्रतीक्षस्तन्जन्म हरैर्वारानुबन्धकृत आसीनं संविसंस्तिष्ठन् भुञ्जानः पर्यटन्महीं चिन्तयानो ह्रीकेशमपश्यत् तन्मयं जगत् ब्रह्मा भवश्च तैत्तय्य मुनिभिर्नारदादिभिः देवैः सानुचरैः साकं गीभिर्विषणमैडयन् सत्यव्रतं सत्यपरं च सत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यामृतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः एकायनोऽसौ द्विफलमूलश्चतुर्षः पञ्चविधेखरात्मा सप्तग्वस्तिविपो नवाक्षो दशस्य धीदुःखगो ह्यादिवृक्षः तमेक एवास्य शतः प्रशस्तस्त्वं सन्निधानं त्वमनुग्रहश्च त्वन्मायया संवितचेतसस्त्वां पश्यन्ति नानान विपश्चितो ये बिभर्षिरूपाण्यबोध आत्मा क्षेमाय लोकस्य चराचरस्य सत्तोपपन्नानि सुखावहानि सताम भद्राणि मोहखलानां त्वज्ज मुवक्षाखिल सत्वधाम्नि समाधिनावेशितचेतसैके त्वत्पादपोतेन महाकृतेन कुर्वन्ति गोवत्सपदं भवाब्धिं स्वयं समुत्तीर्य सुदुस्तरं द्युमन् भवानमं भीममदभ्रमसौहृदाः भवत्पदाम्भोरुः नावमत्र ते निधाय जताः सदनुग्रहो भवान् जेन्ये रविद्दांश विमुक्तमानिनस्त्वजस्तभावा दविशुद्धबुद्धयः आरुह्य किच्छेन परं पदं ततः पतन्त्यधोनादितयुष्मदङ्गयः तथा न ते माधवतावकाः क्वचिद् भसन्ति मार्गत्यव्यधौ सहृद्याः त्वज्जाभिघुत्ता बचरन्ति निर्भया विनायकानीकवत्मूर्धसु प्रभो सत्वं विशुद्धं श्रियते भवान् स्थितौ शरीरिणां श्रेयोपायनं वपुः वेदक्रियायोगतपःसमाधिभिस्तवार्हणं येन जनः समीहते सत्वं न चेद्धातरिदं निजं भवेत् विज्ञानमज्ञानभिदापमार्जनं गुणप्रकाशैरनुमीयते भवान् प्रकाशते यस्य च येन बागुणः न नामरूपे गुणजन्मकर्मभिर्न रूपितव्ये तव तस्य साक्षिणः मनोवचोभ्यां मनुमेयवर्तमनो देवक्रियायां प्रतियन्त्यथापि श्रीकृष्णः शरणं मम शून्यं गृणन् संस्मरयश्च चिन्तयन् नामानि रूपाणि च मङ्गलानि ते क्रियासु यत् त्वश्चरणारविन्दयो रविष्टचेता न भवाय कल्पते दृष्ट्या हरेस्या भवतः पदो भुवा भरोपनीतस्तव जन्मनेशितुः दृष्टाङ्कितां त्वत्पदकैः शुभन्धरैर्दक्षां गां ध्यां च तवानुकम्पितां न ते वभस्वेश भवस्य कारणं विना विनोदं बत तर्कयामहे भवो निरोधस्थितिरप्यविद्यया किचादत्तस्त्वाभयाश्रयात्मनि
मत्स्याश्वकक्षपि निसिंह वराहहंस राजन्यवित् प्रविदृखु कृतावतारः त्वं पाशिनस्तिभुवनं यथाधुनेश भारं भुवोहर जदुतुत्ववन्दनं ते दिष्ट्याम्बते कुक्षिगतः परः परम पुरामुनंसे साक्षात् भगवान् भवायनः माभृद्भयं भोजपते मुखे गोप्ता जदूनां भविता तवात्मजः। श्रीकृष्णः शरणं मम। श्रीशुकोवाच इत्यभिष्टूय पुरुषं जद्दुपनिदं यथा ब्रह्मेशानौ पुरोधाय देवाः प्रत्ययुर्दिव्यम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे गर्भत विष्णोन् ब्रह्मादि कृतस्तुतिर्नाम द्वितीयोऽध्यायः। श्रीकृष्णः शरणं मम। अथ तृतीयोऽध्यायः। शिशुकोवाच अथ सर्वगुणोपेतः कालः परं शोभनः जर्हे वाजन्जन्मक्ष शान्तक्ष ग्रहतारकं दिशः प्रसेदुर्गगनं निर्मलोऽणुगणोदयं महीमङ्गलभूयिष्ठ पुरग्राम व्रजाकरा नद्यः प्रसन्नसलिला हृद्या जलरुहश्रियः द्विजालीकुलसन्नादस्तबका वनराजयः बभौ वायुः सुखस्पर्शः पुण्यगन्धवः शुचि अग्न्यश्च द्विजातीनां शान्तास्तत्तसमिन्धतः मनांसासन् प्रसन्नानि साधूनां सुरद्रहां जायमाने जने तस्मिन् निरुर्दुन्दुभयुदिभिः जगुः किन्नरगन्धर्वाः तुष्टुभुः सिद्धिचारिणाः विद्याधर्यश्च ननुतु रप्सरुभ्युः शमं तदा मम चर्मणयो देवाः सुमनान् समुदान्वितः मन्दं मन्दं जलधरा जगर्जरनुसागरं निशीथितमुद्भूते जायमाने जनार्दने देवक्यां देवरूपिण्यां विष्णुः सर्वगुहाशिरः आविरासीद् यथा प्राच्य दिशेन्दुरिव पुष्कलः तमद्भुतं बालकमम्बुजे क्षणं चतुर्भुजं शङ्खगदायुधायुधं श्रीवत्सलक्ष्मं गलशोभकौस्तुभं पीताम्बरं सान्द्रपयोधुसौभगम् महार्हवैदूर्यकिरीटकुण्डल त्रिखा परिख्वक्तसहस्रकुन्तलम् उद्यामकाञ्चाङ्गदकङ्कणादिभिर्विरोचमानं वसुदेव ऐक्षत स विस्मयोत्फुल्लविलोचनो हरि सुतं विलोक्यानकदुन्दुभिस्तदा कृष्णावतारोत्सवसम्भ्रमोऽस्पृशन् मुदा द्विजोभ्यो युतमाप्तुको गवाम् अथैनमस्तौदवधैर्यपुरुषं परं नताङ्गः कृतदेकृताञ्जलिः स्वरोचिका भारतश्रुतिकाग्रह विरोचयन्तं गतिभिः प्रभावित। वसुदेवाच विदितोऽसि भवान् साक्षात् पुरुषः प्रकृते परः केवलानुभवोऽनन्दः स्वरूपः सर्वबुद्धिदिक् स एवं स्वप्रकृतेदं शिष्टाग्रेत्य गुणात्मकं तदनुत्तरपविष्टः प्रविष्ट इव भाव्यसे यथे मे अविकृताभावस्तथा ते विकृतैः सह नानावीर्याः पृथग्भूतं विराजं जनयन्ति सन्निपत्य समुत्पद्य दृश्यन्तोऽनुगता इव प्रागेव विद्यमानत्वान्न ते खामिः सम्भवः एवं भवान् बुद्ध्यनुमेयलक्षणैर्ग्रहैर्गुणैः सन्नपि तद्गुणाग्रह अनावितत्वाद् बहिरन्तरं न ते सर्वस्य सर्वात्मन आत्मवस्तुनः य आत्मनोद्दिश्य गुणेषु सन्निति व्यवस्यते स्वव्यतिरेकतो बुधः
विनानुवादं न च तन्मनीषितं सम्यक् जतस्त्यामुपादतत् पुमान् त्वत्तोस्य जन्मस्थितसंयमान् विभो वदन्त निहादगुणादिविक्रियात् त्वयीश्वरे ब्रह्मणिनो विरुध्यते त्वदाश्रयत्वादुपर्यते गुणैः सत्त्वं विलोकस्थितये स्वमायया बिभर्क्य शुक्लं खलु वर्णमात्मनः सर्गाय रक्तं रजसो विंहितं कृष्णं च वर्णं तमसा जनात्यै त्वमस्य लोकस्य विभोरिक्षुगैर्गृहेऽवतीर्णोऽसि ममाखिलेश्वरः राज्यन्यसंज्ञासुरकोटियूथपैर्निर्व्यूहमाना निहनिक्यसे च मुहुः अयं त्वसभ्यस्तव जन्मनौ गृहे श्रुत्वा गजांस्तेऽन्यवधीत् सुरेश्वरः सतेवतारं पुरुषैः समर्पितं श्रुत्वाधुनैवाभिसरत्युदायुधः शिशुकोवाच अथैनमात्मजं वीक्ष्य महापुरुषलक्षणं देवकी तमुपाधावत् कंसाद्भीता शुचिस्मितः देवक्युवाच रूपं यत्तत्प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणो निर्विकार सत्तामात्रं निर्विशेषं निरीहं सत्वं साक्षात् विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूते ख्वादिभूतं गतेषु व्यक्ति अव्यक्तं कालवेकेन जाते भवानेकः शिष्यते शेखसंज्ञः जो अयं कालस्य तस्य ते अव्यक्तबन्धो चेष्टामाहु चेष्टतेजेन विश्वं निमेखादिवत्सरान्तो महीयांस्तं तेषां क्षेमधाम प्रवत्ते मर्त्योर्मृत्योर्व्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाद्यगच्छत् त्वत्पादाब्जं प्राप्य यदीक्षयाद्यः स्वस्थः सेते मृत्युरस्मादिपैति श्रीकृष्णः शरणं मम श्रीकृष्णः शरणं मम श्रीकृष्णः शरणं मम सत्वं घोरादुग्रसेनात्मजान्नस्तहितस्तान् भित्तिवित्ता साहसी रूपं चेदं पौरुषं ध्यानधिष्ठयां मा प्रत्यक्षं मांसदिशां कृपिष्ठाः जन्मते मज्जसो पापो मा विद्यान् मधुसूदन समुद्विजे भवेद्धेतो कंसादहमधीरधिः उपसंहर विश्वात्मन् नदो रूपमलौकिकं शङ्खचक्र गदा पद्मस्याजिष्टं चतुर्भुजं विश्वं यदेतत्त्वनो निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगो अभूदहो निलोकस्य विडम्बिनं तत् श्री भगवानुवाच तमेव पूर्वसर्गेभ्यः कृष्णे स्वायंभुवो सति तदायं सुतपानाम प्रजापतिर्कल्मकः युवां वै ब्राह्मणो दिष्टो प्रजासर्गे यथा तथा सन्निमेन्द्रियग्राम ते पाथे परमं तपः बर्खवाता तप हिम धर्म काल गुणाननो सहमानव श्वासरोधवि निर्धूत मनोमलौ शीर्ण पर्णानिलाहार बुप्सान्तेन चेतसाः मत्तः कामान् भीप्सन्तौ मधाराधनमीहतुः एवं वां तप्तोस्तीव्रं तपः परम दुष्करं दिव्यवर्षसहस्राणि ददर्शेत् जुमदात्मनौ तदा वां परितुष्टेह ममुना बपुखानघे तपसा श्रद्धया नित्यं भक्त्या च हृदि भावितः प्रादुरासंवरदराडु युवयोः कामदृशया ब्रियतांबर इत्युक्ते मादिशो मां पितं सुतः अजुष्टाग्राम्य विषया वनपत्यौ च दंपति न ब्रवाथे अपवर्गं मे मोहितं मम माया गते मयि युवां लब्ध्वा वरं मत्सदृशं सुतं ग्राम्यान् भोगान् भुञ्जाथां युवां प्राप्तमनोरथौ अदृष्टन्यतमं लोके शीलौ धैर्यगुणः समम् अहं सूतो वामभवं विष्णुगर्भ इति श्रुतः
तयोर्वा पुनरेवाह मदित्यामास कश्यपात् उपेन्द्र इति विख्यातो वामनत्वाच्च वामनः तृतीयोऽस्मिन् भवेऽहं वै तेनैव वपुखात् वां जातो भूयस्तयोरेव सत्यं मे ब्राहितं सति एतत् वां दर्शितं रूपं प्राग्जन्मस्मरणाय मे नान्यथा मद्भवं ज्ञानं मर्तलिङ्गेन जायते युवां मां पुत्रभावेन ब्रह्मभावेन चास्कृत चिन्तयन्तौ कृतस्नेहौ यस्येथे मम गतिं पराम्। श्रीशुक उवाच इत्युक्त्वा सिद्धरिस्तूष्णीं भगवानात्ममायया पित्रोः सम्पश्यतो सद्यो बभूवः प्राकृतिशशु ततस्य शौर्यैर्भगवत्प्रचोदितः श्रुतं समादाय शशोतिकागृहात् यदा बहिर्गन्तुमिपेयखत्तुरिहजा जाजोगमाया जनिनन्दजायया तया हतः प्रत्यस्सर्वत्र सुद्वास्ते कुपैरे कपिशायिते क्वत् द्वारस्तु सर्वापहिता दुरात्यया बृहत्कपाटाय सखीलशृङ्खलैः तां कृष्णवाहे वसुदेव आगते स्वयं व्यवर्यन्त यथा तमोरवेः बबर्कपर्जन्योपांशुगर्जितः शेखोऽन्यगाद्वारि निवारयन् फणैः मघोनिबर्घ्यत्सकृदया यमानुजा गम्भीरतुयौघजवोर्मिफेनिला भयानकावर्तसताकुला नदी मार्गं ददौ सुन्दरीवः श्रियपते नन्दव्रजं सैरुपेत तत्तान् गोपान् प्रसुप्तान् उपलभ्य निद्रया श्रुतं यशोदाशयने निधाय तत्सुत्तामुपादाय पुनर्गृहान् गात देवक्या शयनेन्यस्य वासुदेवोऽथ दारिकां प्रतिमुच्य पदोर्लोह मास्ते पूर्ववदावितः यशोदानन्दपत्नी च जातं परमबुद्ध्यत न तल्लिङ्गं परिश्रान्ता निर्दयापगतस्मृतिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे कृष्णजन्मनि तृतीयोऽध्यायः श्रीकृष्णः शरणं मम। अथ चतुर्थोऽध्यायः। श्रीशुक उवाच बहिरन्तः पुरद्वारः सर्वाः पूर्ववदाविताः ततो बालध्वनिं श्रुत्वा गृहपालाः समुत्थिताः ते तु तूर्णमुपव्रज्य देवक्या गर्भजन्म तत् आचक्षुर्भोजराजाय यद्विघ्नः प्रतीक्षते सोतल्पात् तूर्णमुत्थाय कालोऽयमिति विह्वलः श्रुतिगृहमगात् तूर्ण प्रस्खलन्मुक्तमूर्धजः तमाह भ्रातरं देवी कृपणाकरणं सति स्नेहेयं तव कल्याणस्त्रियां मां हन्तुमर्हसि बहवे हिंसिता भ्राता शिशवः पावकोपमः त्वया देवैः निशिष्टेन पुत्रिकैका प्रदीयतां नन्महं ते यवरजादीनाहत्सुता प्रभो दातुमर्हसि मन्दाया अंगे मां चरमां प्रजं। श्रीशुक उवाच उपगुह्यात्मजामेवं रुदत्यादीनदीनवत् याचिस्तस्तां विनिर्भत्स्य हस्तादीक्षादिके खलः तां गृहीत्वा चरणयोर्जातमात्रां शशशताम् अपोथ यक्षिलापृष्ठे स्वार्थोन्मूलितसौहृदः सा तत्सधातः समुत्पत्य सद्यो देव्यंबरं गता अदृश्चिन्तानुजा विष्णु सायुधाष्टमहाभुजा दिव्यग्रस्तगम्बराले पत्रत्नभरणभूषिता धनुः सुलेखचर्मासि शङ्खचक्रगदाधरः सिद्धाचरणगन्धर्वे रप्सरः किन्नरोगरैः उपाहितो रुभल्भिः अस्तूयमाने तमब्रवीत् किं मया हतया मन्दः जाता खलु त्वान्कृतः जत्का वा परवशत्तुर्मा हिंसे कृपणान्विता इति प्राभाख्यतां देवी माया भगवती भुवि बहुनामनिकेतेषु
बहुनाम बभूवः तया भीतमाकर्ण कंसः परम विस्मितः देवकीं वासुदेवं च विमुच्य प्रसितो ब्रवीत अहो भग्निजहो भाम मायावां बत पाप्मना पुरुषात् एवाप्य बहवो हिंसिताः सुताः सत्वं त्यक्तकारुण्यस्त्यज्ञाति सुहृतः खलु कान् लोकान् वै गमिष्यामि ब्रह्मैव देवमप्यनितं भक्ति न मर्त्या एव केवलं यद्दृश्यमबाधहं पापः ससुरनिहता वक्षिष्णुन् मां शोचतं महाभागा वात्मजान् स्वकृतं भुजः जन्तवो न सदैकत देवाधीनास्तदाशते भुवि भौमानि भूतानि यथा जान्त्यपयान्ति च नायामात्मा तथैतेषु विपर्येति तथैव भूः यथाने बंविदो भेदो यत् आत्मविपर्खयः देहि योग वियोगौ च संसेतन्न निवर्तते तस्याद्भद्दे स्वतनयान् मया व्यपादितानपि मानुषो च यतः सर्वस्वकृतं विन्दते वशः यावद्भूतोऽसि हन्तास्मीत्यात्मानं मन्यते स्वदिक् तावत् त्वदभिमानयज्ञो बध्यबाधकता मियात् श्रीकृष्णः शरणं मम। क्षमध्वं मम दये दौरात्यं साधवो दीनवत्सलः इत्युक्त्वा सुमुखपादौ श्यालः शस्तो रथाग्रहीत मोचयामास निगणाद विशब्दः क्यन्यकागिरा देवकीं वासुदेवं च दर्शयान्नात्मसौहृदं भ्रातुः समनुतप्तस्य क्षान्तारोखां च देवकी व्यसिच वसुदेवश्च प्रहस्य तमुवाचः एवमेतन्महाभाग यथा वदसि देहिनाम् अज्ञानप्रभवाहन्धि स्वपैरेति भिदाजतः शोकहर्क भयद्वेक लोभमोहमदान्वितः मिथो घ्नन्त न पश्यन्ति भवैर्भावं पृथग्विदशः श्रीशुक उवाच कंस एव प्रसन्नाभ्यां विशुद्धं प्रतिभाकितः देवकी वसुदेवाभ्या मनुज्ञातु विशद्गृहं तस्यारात्रं व्यतीतायां कंसः आहूय मन्त्रिणः तेभ्यः आचष्ट तत्सर्वं यदुक्तं योगनिद्रया आकर्ण्य भर्तुगदितं तमोचुर्देवशत्रवः देवान् प्रतिकृतामर्ख दैतेयानातिको विदाः एवं चेत्तर्हि भोजेन्द्र पुरग्रामव्रजादिषु अनिर्दशान् निर्दशांशु हनिख्यामोद्य वैशिषून् किमुद्यमैः करिष्यन्ति देवाः समरभीरवः नित्यमुद्विग्नमनसो जयाघोषैः धनुष्सतः अस्य तस्ते शरभ्रातैर्हन्यमानाः समन्ततः जिजीविषव उत्सृज्य पलायनपराययुः केचित् प्राञ्जलयोधीना न्यस्तशस्त्रादेवौकसः मुक्तकञ्चशिखः केचित् भीतास्मा इति वादिनः न त्वं विस्मितशस्त्रास्तान् विरथान् भयसंवृतान् हंसन्यक्तासविमुखान् भग्नचापनुद्युध्यतः किं वै क्षेमै शूरैर्विविधैर्धैर्यसंयुगविक्तनैः रहोजुखा किं हरिणा शम्भुना वा विनौकसा किमित्तनेलम्पिवीर्येण ब्रह्मणा वा तपस्यता तथापि देवा स्वपत्न्यानपेक्षा इति मन्महे ततस्तन्मूलखनने नियुक्षास्नान्नपुत्रतान् यथा मयेङ्गे समुपक्षितो निभिर् शक्यत्यरेरुणपदिश्चिकिष्टुतं यथेन्द्रियग्रामोपेक्षितस्तथा रिपुर्महान् बद्धबलो न चाल्यते मूलमिह विष्णोर्देवानां च तद्धर्मः सनातनः
तस्य च ब्रह्मगोपितास्तापो यज्ञः स दक्षिणः तस्मात् सर्वात्मनः राजन् ब्राह्मणन् ब्रह्मवादिनः तपस्विनो यज्ञशीलान् गास्यहन्मो हविर्दुधाः विप्रा गावश्च वेदाश्च तपः सत्यं दमः शमः श्रद्धा दया तितिक्षा च क्रतवश्च हरेस्तनुः स हि सर्वसुराध्यक्षो ह्यसुरिद्युद्गुहाशयः तन्मूला देवता सर्वा शेश्वराः सचतुर्मुखाः अयं वै तद्वधोपायो यदीशीणां विहिष्टनं शिशुकोवाच एवं दुर्मन्त्भिः सह सम्मन्त दुर्मतिः ब्रह्महिंसा हतं मेने कलापासावितुषुरः सन्निध्यस्य साधुलोकस्य कदने कदनप्रियान् कामरूपधरान् दीक्षु दानवान् गेहमाविशत ते वैरजः प्रकृत्यस्तमास मूढचेतसः सतां विद्येकमाचेरुरारतगतमितव्ययः अयुषीयः यशो धर्म लोकानाशिख एव च हन्ति श्रेयांसि सर्वाणि पुंसां महदतिक्रमः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे चतुर्थो अध्यायः। श्रीकृष्णः शरणं मम श्रीकृष्णः शरणं मम श्रीकृष्णः शरणं मम। अथ पंचमो अध्यायः। नन्दस्त्वात्मजम् उत्पन्ने जातहादो महामनः आहूयान् विप्रान् वेदज्ञा स्नातः शुचिरिलङ्कृतः वाचित्वा स्वस्तैनं जातकर्मात्यजस्य वै कारयामास विधिवत् पितृदेवार्चनं तथा धेनूनां नित्यते प्रादात् विप्रेभ्यः समलङ्कृते तिलादीन् सप्तरत्नौघ सातकौम्भावरावृतान् कालेन स्नानशौचाभ्यां संस्कारैस्तपसेज्यया सुधृण्यन्ति दनैः सन्तुष्टा द्रव्यन्यात्मा विद्यया सौमङ्गल्यगिरिविप्राः सूतमागधवन्दिनः गायकाश्च जगुर्नेदुर्भेयो दुन्दुभयो महो व्रजः सम्मिष्टसंशक्तिद्वाराजि गृहान्तरः चित्तध्वजपताकास्त कचलैः पल्लवतोरणैः गावो वृका वत्सतराः हरिद्रा तैलरूखिताः विचित्ता धातुर्बहस्ग्रस्काञ्चनमालिनः महार्हववस्त्राण भाणकञ्चकोष्णिभूषिताः गोपाः समाययुः राजान् ननोपायान् पाणयः गोपाश्च कर्ण्यमुदिता यत्सोदायाः शतोद्भवम् आत्मनं भूखयाञ्चक्रुर्षट्कल्पाञ्जनादिभिः नवकुङ्कुमकिञ्चित् कल्मुखपङ्कजभूतयः बिलभिस्त्वरितं जग्मुः पृथुशून्यश्चलुत्कुचाः गोप्याः समुष्टमणिकुण्डलस्किनिष्कठ्यश्चिताम्बरा पतिसखिच्यातु माल्याम्बरखराः नन्दालयः स्ववलया व्रजति विरोज्या लोलुक कुण्डलपयोधर हारशोभा ताः आशीख प्रयुज्यन्ना शिस्तिरं पहिते बालके हरिद्राचूर्णतैलाभिः सिचन्त्यो जन्म मुज्जगुः आवद्यान्तः विचित्राणि वदित्राणि महोत्सवे कृष्णो विश्वेश्वरेऽनन्तो नन्दस्य व्रजमागते गोपाः परस्परं धृष्ट्वा दग्धिक्षीरघृताम्बुभिः आसिच्यन्तो विलिप्यन्तो नवीनैतश्च चेक्षुभिः नन्दो महामनस्तेभ्यो वासो लङ्कारगोधनं सूतमागध वन्दिभ्यो येन्ये
विद्योपजीविनः तस्तैः कामैरदीनात्मा यथोचितमपूजयत विष्णोराराधनार्थाय स्वपुत्रस्योदयाय च। रोहिणी च महाभाग नन्दगोपभिनन्दिता व्यचरत् दिव्यवशः स्नग्कण्ठभरणभूषिता। तत् आरभ्य नन्दस्य व्रज सर्वसमिद्धिमान् हरेर्निवासात्मगुणैः रमाक्रीडमनुनृपः। गोपान् गोकुलरक्षायां निरूप्य मथुरां गतः नन्दः कंसस्य वार्केक्यं करं दातुं कुरुद्वहः। वसुदेवः उपश्रुत्य भ्रातरं नन्दमागतं ज्ञात्वा दत्तकरं राज्ञे ययौ तदवमोचनं। तं दृष्ट्वा सहसोत्थाय देहः प्रणमिवागतं प्रीतः प्रियतमं दोर्भ्यां सस्वजे प्रेम विह्वलः पूजितः सुखमासीनः पृष्ठान्नामायमादितः सशक्तिधीः स्वात्मजयो हृदमाह विशाम्पते दिष्टया भ्रातरः प्रवास इदानीं प्रजस्यते प्रजाशया निवृत्त्या प्रजाजत् सम्पद्यतः दृष्टा संसारचक्रेऽस्मिन् वर्तमान पुनर्भवः उपलब्धो भवानद्य दुर्लभं प्रियदर्शनं नैकत्य प्रियसंवासः सुहृदां चित्तकर्मणाम् ओघेन व्यूह्यमानानां प्लावनानां स्तोत्रसो यथा क्वचित् पशव्य निरुजं भूर्यम्बु तृणविरुधं गुहध्वनं तदधुना यत्तास्ते त्वं सुहृद्वितः भ्रातर्मम श्रुतः कश्चिन्मात्रा स भवद्व्रजे तातं भवन्तमन्वानो भवद्भ्यामुपलालितः। श्रीकृष्णः शरणं मम श्रीकृष्णः शरणं मम श्रीकृष्णः शरणं मम श्रीकृष्णः शरणं मम श्रीकृष्णः शरणं श्रीकृष्णः शरणं मम। पुंसस्तिवर्गो विहितः सुहृदो ह्यनुभावितः न तेख किल्चिमानेषु तिवर्गोऽर्थाय कल्पते। नंद उवाच अहो ते देवकी पुत्रा कंसेन बहवो हताः एकावशिष्टा वरजा कन्या सापि दिवां गता। नूनं हृदिष्टनिष्ठो य मदिष्ट परमो जन अदृष्टमात्मनस्तत्त्वं यो वेद न समुह्यति। वसुदेव उवाच करो वायि बर्हिको दत्तो राज्ञे दृष्ट्वा भयं च वः नेहे स्थेयं बहुतिथं सन्तुत्पातश्च गोकुले। श्रीशुक उवाच इति नन्दादयो गोपा प्रोक्तास्ते शौरिणा ययुः अनोभ्यरिन् दुदुद्यतैस्तमनुज्ञाप्य गोकुलं। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे नंद वसुदेव संगमो नाम पंचमो अध्यायः। श्रीकृष्णः शरणं मम श्रीकृष्णः शरणं मम। अथ षष्ठो अध्यायः। श्रीशुक उवाच नन्दः पथिवचः सौरेर्न मृखेते विचिन्तयन् हरिजगां शरणमुत्पाताङ्गमशङ्कितः कंसेन प्रहिता घोरा पूतना बालघातिनी शिशुश्चचार निघ्नन्ति पुरग्रामवजादिषु न यत्र श्रवणादीनि रक्षोघ्राणान् स्वकर्मसु कुर्वन्ति सात्वतां भ्रातुर्यतु धान्यश्च तत्र हि सा खेचरी कदोपेत्य पूतनानन्दगोकुलं योकृत्या मायात्मानां प्रविशात् कामचारिणी ताकेशबन्ध्या वथिखात्मल्लिकां विहन्नितम्बस्तनकिचं मध्यम्यां सुभाषसं कम्पितकर्णभूषणत्तिखोल्लसत्कुन्तलमण्डिताननां बगलुस्थिपाङ्गसविसर्गवीक्षतैर्मनोर्हरन्ति वनितं व्रजौकसां
अमस्तमं भोज्यकरेण रूपिणीं गोप्यः श्रियं दुष्टिमिवागतां पतिं बालगृहस्तत्विचिन्वति शिशून् यदीक्षयानन्दगृहे सततकं बालं प्रतिच्छिन्न निजो ऋतेजसं ददर्श तल्पेऽग्निमिवाहितं भसि विबुध्यतं बालकमारिकाग्रहं चराचरात्मा सन्मीलिते क्षणः अनन्तमारोपयदकमन्तकं यथोरगं सुप्तव बुद्धिरज्जुधि तां तीक्ष्णचिन्ता मतिवामचेष्टितां भिक्षान्तरां कोशपरीक्षदाशिवत् वरिष्ठियं तत्प्रभया च धर्खिते निरीक्ष्माणे जननीं ह्यप्रतिष्ठतां तस्मिन् स्तनं दुर्जरवीर्यमुल्बणं घोराङ्कमादाय शिशोर्दयितावथ गाढं कराभ्यां भगवन् प्रपीड्य ततः प्राणैः समं लोकसमन्वितो पिबत् सामुञ्च मुञ्जालमिति प्रभाकिनी निपीड्यमानाखिलजीवमर्मणि बिभित्य नित्यचरणौ भुजो मुहुः प्रसन्नगाता क्षिपतिरुरोधः तस्यास्वनेनातिगभीरहंसा सद्भिर्महीत्यौश्च चचालसग्रहाः रसादिशश्च प्रतिनिधिरे जनाः पेतुचितौ व्रजनिपातशङ्कया निशाचरित्थं व्यथितस्तनाभ्यसुर्व्यादाय केशांश्चरणो भुजावपि प्रसर्यगृष्टे निजरूपमस्थिता बजाहतो वृत्त इवापतन्निपः पतमानोऽपि ते दिष्टभ्यूत्यन्तरद्युमान् चूर्णायामास राजेन्द्र महादासीत् तदद्भुतम् ईखामात्रोग्यदंष्टायं गिरिकन्दननासिकं गण्डशैलस्तनं रौद्रं प्रकीर्णारुणमूर्धजम् अन्धकूप गभीराक्षं पुलिनारोहभाषणं बद्धसेतुर्भजोर्वङ्घि शून्यतोपहृदोदरं स्नस्तस्तु स्मः तद्वीक्ष्य गोपा गोप्यः कलेवरं पूर्वन्तु तन्नि स्वनितभिघ्नकर्मणमस्तकाः।